द्रमण्यभूतो तैखवे नमः बाहुव्यामुतते नमः जातेरदृशिवा तनोरघोरा पापकासने तयानस्तन्वा शन्तमया गिरिशन्दाभीचकाशीः जामिकुङ्गिरिशन्दास्ते विवृकस्तभे शिवाङ्कृताङ्कुरुमाय गुंशेः पुरुखं जगता शिवेन वचसा त्वा गिरिसाक्षापदामसि यथारः सर्वजगदैस्मगुंशुमना शताद्यवो चैवक्ता प्रथमो देभ्यो भिककाहि सर्वाण्यं भयन् सर्वं चातु धान्यो धराचीः पराशुवासवजस्तामरो अरुणद्रुः स्वमङ्गलाः जे चैनकुङ्रुद्रा अभितो दिश्रिताः सहस्रशो वैखाकुङ्हेडईमहे अशौजो वसर्पतिनीलग्रीवो विलोहिता उदयनङ्गोपा अदृशन्नदृशन्नुदाहर्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवा यः सहस्राक्षाय मीडुके यतो जयसि सुत्वानो हन्तेभ्यो करन्नवः प्रमुञ्च धन्वानस्तमुभयो रात्रियोर्जाम्मा जशते हस्तैकवः पराता भगवो पपाभिजन्धनुः कप्रतिनो विशल्यो वाडमा उता अनेसन्नशिजायिकवा पुरुषनिकङ्गति